नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं रामायणस्य तृतीयभागस्य आलोचनां कुर्मः। पंपा सरोवरस्य शोभां वीक्ष्य श्रीरामः व्याकुलः अभवत्। व्याकुल श्रीरामं धैर्यं धर्तुं लक्ष्मणः एव अकथयत्। राम लक्ष्मणौ पंपा सरोवरात् ऋष्यमुखपर्वतं प्रति अगच्छताम्। ऋष्यमुखपर्वतस्य अधिपतिः सुग्रीवः आसीत्। सुग्रीवः ऋष्यमुखपर्वतम् अध्यवसत् इत्युक्ते निवासम् अकरोत्। सुग्रीवपक्षतः हनुमान् रामलक्ष्मणाभ्यां सह अमीलत्। हनुमान् रामलक्ष्मणात् सीतापहरणवार्ताम् अशृणोत्। सीताम् आनेतुं लक्ष्मणं हनुमान् प्रतिश्रुतिम् अददात्। रामसदृशः सुग्रीवः पत्नीविरहखिन्नः आसीत्। सुग्रीवस्य मैत्री श्रीरामेण साकम् अभवत्। सुग्रीवस्य पत्नी तारा आसीत्। सुग्रीवपत्नी तारा नाम सुग्रीवस्य या पत्नी आसीत् तारा तां च तारां बलिः अपहरणम् अकरोत्। रामस्य सविधे सुग्रीवः बलिवधाय प्रतिज्ञां चकार इत्युक्ते अकरोत्। जटायोः सकाशात् सीतापहरण विषय श्रवणात् परं द्वितीये श्रीरामः सुग्रीवात् सीतापहरण वार्ताम् अश्रौषीत् इत्युक्ते आदौ श्रीरामः जटायोः सकाशात् सीतापहरणस्य वार्ताम् अशृणोत्। ततः परं सुग्रीवात् सीतापहरण विषयम् अयं श्रीरामः अशृणोत्। सीता लंकापुरी गमन समये ऋष्यमुखपर्वते वस्त्रमाभूषणमुत्तरीयादिकं पातयित्वा अगमत्। ऋष्यमुखपर्वतात् सीतायाः उत्तरीयवस्त्राभूषणानि सुग्रीवः संगृह्य गुहागारे संचयामास। उत्तरीयवस्त्राभूषणानि दृष्ट्वा सुग्रीवः सीतायाः इति अन्वमिनोत् इत्युक्ते अनुमानम् अकरोत्। उत्तरीयवस्त्राभूषणानि आनीय सुग्रीवः श्रीरामं दर्शयामास। सुग्रीवः श्रीरामं सान्त्वयामास। सुग्रीवस्य
दुःखस्य कारणं श्रीरामः सुग्रीवम् अपृच्छत्। सुग्रीवस्य सहायतायै श्रीरामः शपथम् अकरोत्। सुग्रीवः बलेः प्रतिशोधाय श्रीरामं प्रेरयत्। एकेन वाणेन 7 सालवृक्षान् श्रीरामः बिभेद इत्युक्ते भेदम् अकरोत्। यदा एकेन वाणेन युगपत् श्रीरामः 7 सालवृक्षान् बिभेद तदा श्रीराम पराक्रमे सुग्रीवः विश्वसत् नाम विश्वासम् अकरोत्। सुग्रीवः आदौ बालेः सकाशात् पराजयमाप्नोत्। बालेः पराजयमाप्य सुग्रीवः मतंगवनं प्रविशत् इत्युक्ते प्रवेशम् अकरोत्। श्रीरामः युद्धसमये सुग्रीवं गजपुष्पलतां धर्तुम् उपदिदेश इत्युक्ते उपदेशम् अददात्। बालेः पत्नी रोमावली आसीत्। बालीं श्रीरामः मारयामास। बालेः पुत्रस्य नाम अंगदः आसीत्। बालेः दाह संस्कारं श्रीराम लक्ष्मण सुग्रीवाः अकुर्वन्। अंगदस्य राज्याभिषेकं श्रीरामः कारयामास। सुग्रीवस्य राज्याभिषेकात् परं रामलक्ष्मणौ प्रस्रवणपर्वतस्य गुहायां वासम् अकुरुताम्। वर्षर्तोः मासचतुष्टयं प्रस्रवणपर्वते यापयितुं श्रीरामं लक्ष्मणः एव अवदत्। किष्किन्धाकाण्डस्य 28 अध्याये वर्षर्तोः इत्युक्ते वर्षाऋतोः वर्णना वर्तते। हनुमान् सैनिकान् समवेतान् कारयितुं सुग्रीवम् आदिशत्। श्रीरामः शरदृतुं दृष्ट्वा सीतावियोगजन्याम् असह्यपीडाम् अन्वभूत् इत्युक्ते अनुभवम् अकरोत्। लक्ष्मणः अंगदं सुग्रीवं प्रति प्रेषयामास इत्युक्ते प्रेषणम् अकरोत्। सुग्रीवः लक्ष्मणं क्षमाम् अददात् इत्युक्ते क्षमाम् अयाचत। सुग्रीवस्य आदेशेन हनुमान् वानरसैनिकान् समवेतान् कारयामास। श्रीरामः नामाङ्कितमुद्रिकां हनुमते अददात्। हनुमान् श्रीराम प्रेषितां नामाङ्कितमुद्रिकां सीतायै प्रायच्छत् इत्युक्ते अददात्। हनुमान् अंगदौ दक्षिणदिशं प्रति अगच्छताम्। स्वयं प्रभा एका तापसी भवति।
तापसी स्वयं प्रभा वानरान् दक्षिण दिश गुहां प्रति प्रेषयामास। दक्षिण दिग्गुहायाः वानरान् तापसी स्वयं प्रभा निष्कासयत्। अद्य एतावत् पर्यन्तं रामायणस्य तृतीयभागस्य आलोचनां वयं कृतवन्तः। श्वः पुनः रामायणस्य चतुर्थभागस्य आलोचनां वयं करिष्यामः। अस्मात् सर्वेभ्यः धन्यवादाः। नमो नमः।